महागणाधिपतये नमः। महासरस्वत्यै नमः। श्रीविष्णुरूपाय नमः शिवाय। वागर्धाविवसंरक्तौ वागर्धप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीक्रोधिनाम संवत्सरमु दक्षिणायनमु हिमवंत ऋतु मार्गशीर्षमासमु कृष्णपक्षमु अष्टमी ఇందువాసనం। ఈరోజు సనాతన పద్ధతిలో జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి, ఈరోజు సనాతన పద్ధతిలో వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి వేదమాత యొక్క ఆశీస్సులు, అనేక శుభాభివందనములు, ఆశీర్వచనములు। ఓం శతం జేన శరదో వర్ధమాన ఇత్యపినికమో భవతి శతమితి శతం దీర్ఘమాజృమరుతజేన వర్ధయంతి శతమేనమేవ శతాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః। ఆయుర్దా అగ్నే హవిషోజుషానో ఘృతప్రతీకో ఘృతజో నిరేధి घृतं पीत्वा मधुचारुगव्यं वितेव पुत्रमभिरक्षतादिमम्। ॐ या जाता ओषधयो देवेभ्यस्त्रियुगं पुरा मन्दामि बभ्रूणामहगुं शतं धामानि सप्त च शतं वो अम्बधामानि सहस्रमुत वोरुहः अथाशतक्रत्वो यूयमिमं मे अगदं कृता पुष्पावते प्रसोवते फलिनीरफला उता अश्वा इव सजद्वरेर्वेरुधः पालयिष्णवः ओषधीरिति मातरस्तद्वो देवीरुमब्रुवे रपाकुंसि विघ्नतीरितरपश्चातयमानाः अश्वत्थेवो निषदनं पर्णेवो वसतिः कृता गोभाज इत्किलासथ यत्स्वनमथ पूरुषम् यदहं वाजयन्निमा ओषधीरुहस्त आदधे आत्मा यक्ष्मस्य नश्यति पुरा जीवगृभो यथा यदोषधयः सङ्गच्छन्ते राजानः सपिताविव विप्रः सोच्यते भिषग्द्रक्षोहामीव चातनः निष्कृतिर्नाम वो माता धायूजग्गुस्थसंकृति सराः पतत्रिणे स्थनजदामयति निष्कृता संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानतु संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसेय आयत्सम्भूतं भूतम् चित्रकेतुः प्रभानाभान् सम्भान ज्योतिष्मागुस्तेजस्वानातभग्गस्तपं नभितपन्नो रोचनो रोचमानः शोभनः शोभमानः कल्याणः शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।